माङ्गल्यवृद्धिस्तोत्रम्। कार्याम्पेषु सर्वेषु दुःस्वप्नेषु ससत्तम अमङ्गलेषु दृष्टेषु यज्जप्तव्यं ददुच्यताम्। येनारम्भाच्च सिद्धयन्ति दुःस्वप्ने शोभशान्तये अमङ्गलानां दृष्टानां परिहारच्च जायते। जनार्दनं पूतपतिं जगद्गुरुं स्मरन् मनुष्य सदनं महामुते दुष्टान्यशेषान्यपवहन्ति सदायति अशेषकार्याणि च यान्यपीप्सति। श्रुष्णुष्वशान्त्य गददो ममाखिलं वदामि यत्ते द्विजवर्यमङ्गलं। सर्वार्थसिद्धिं प्रददाति यत्सदा निहन्त्य शेषानि सपादकानि। प्रतिष्ठितं यद्र जगत्सरासरं जगत्त्रये यो जगतच्च हेतुः। जगत्सपाद्यति स यस्य सर्वदा ममास्तु माङ्गल्यवृद्धये हरिः। व्योमाम्बु वायवग्नि महीस्वरूपैः विस्तारवान् यो नुदरो नुभावात् अस्तूल सूक्ष्मस्त सददं परमेश्वरा ममास्तु माङ्गल्यवृद्धये हरिः। यस्मात् परस्मात् पुरुषातनन्दात् अनादिमध्यादधिकं न किञ्चित् स हेतुः परमेश्वरेश्वरो ममास्तु माङ्गल्यवृद्धये हरिः। हिरण्यगर्भार्जुत रुद्ररूपी सृजत्यशेषं परिपातिहन्ति गुणाक्रनीर्यो भगवान् स सर्वदा ममास्तु माङ्गल्यवृद्धये हरिः। परसुराणां परमोऽसुराणां परो यदीनां परमो मुनीनां परसमस्तस्य स यस्य सर्वदा ममास्तु माङ्गल्यवृद्धये हरिः। द्यादो मुनीनामपकल्मषैर्यो ददाति मुक्तिं परमेश्वरः मनोभिरामः पुरुषः स सर्वदा ममास्तु माङ्गल्यवृद्धये हरिः। सुरेन्द्र वैवस्ततविद्दपाम्बुव स्वरूपरिभि परिपादियो जगत् स शुद्धः परमेश्वरेश्वर ममास्तु माङ्गल्यवृद्धये हरिः। यन्नाम संकीर्तनमो विमुच्यते हि अनेकजन्मार्जित पापसञ्चयात् पापेन्द्रनाग्निः सदैव निर्मलो ममास्तु माङ्गल्यवृद्धये हरिः। येनातृतेयं तरणीरसातलात् अशेषसृष्टिस्थितिकरणादिकं बिभर्ति विश्वं जगतः समूलं ममास्तु माङ्गल्यवृद्धये हरिः। पातेषु वेदा जठरे सरासरं रोमश्वशेषा मुनयो मुगे मगाः यच्चेश्वरे सस्य स सर्वदा प्रभुः ममास्तु माङ्गल्यवृद्धये हरिः। समस्त्य अङ्गमयं वपुः प्रभोः यस्याङ्गमीचेच् वरसंस्तुतस्य वराहरूपी भगवान् स सर्वदा ममास्तु माङ्गल्यवृद्धये हरिः। विशोप्य सर्वोददो यस्मं ददारदात्रीं जगतच्च यो भुवं यज्ञेश्वरया यज्ञपुमान् स सर्वदा ममास्तु माङ्गल्यवृद्धये हरिः। पातालमूलेश्वर भोगिसंहदो विनस्य पादौ पृथ्वीं च प्रपदः यस्योपमानं न बभूव सोऽस्यतो ममास्तु माङ्गल्यवृद्धये हरिः। सकर्मयस्य स ब्रह्मीति मुहुः सनन्दनात्यैर्जनलोकसंसृतैः श्रुतं जयेत्युक्तिपरः स सर्वदा ममास्तु माङ्गल्यवृद्धये हरिः। एकार्णवात्यस्य महीयसो महीम् आदाय वेदेन कमुत्पदिश्यतः न दम्बपुर्योगिवरैः स सर्वदा ममास्तु माङ्गल्यवृद्धये हरिः। हदो हिरण्याक्षमहासुरः पुराणपुंसा परमेन येनः वराहरूपस्य पतिः प्रजापति ममास्तु माङ्गल्यवृद्धये हरिः। दंष्ट्राङ्गराळं सुरपीदिनाशकं कृतं वपुर्दिव्य नृसिंहरूपिणा
त्रातुं जगत्येद स सर्वदा प्रभुः ममास्तु माङ्गल्यवृद्धे हरिः दैत्येन्द्रषु स्थलदारदारुणै करेरुहैवर्यः करगसाधुकारिभिः चिच्छेदलोकस्य भयानि सोच्युते ममास्तु माङ्गल्यवृद्धे हरिः तन्दान्तदीप्तद्युतिर्निर्मलानि यः सकारि सर्वाणि दिशाममुखानि निनाद वित्रासितदानवो ह्यसौ ममास्तु माङ्गल्यवृद्धे हरिः यन्नाम सङ्कीर्तनमो महाभयात् विमोच माम् आप्नोति न संशयं नरः स सर्वलोककार्तिहरो नृगेसरी ममास्तु माङ्गल्यवृद्धे हरिः सटाकराल प्रमनानि लाहदाः स्फुटर्दि यस्यां पुत्रा सम्मन्ततः स दिव्यसिंह स्फुरितानलेशनो ममास्तु माङ्गल्यवृद्धे हरिः अदीक्षणज्योतिषु रश्मिमण्डलं प्रलीनमीशन्न रराजपास्वतः सुदससाङ्गस्य स दिव्यरूपदृक् ममास्तु माङ्गल्यवृद्धे हरिः अशेषदेवेश नरेश्वरेश्वरै सदा स्तुतं यच्चरितं महात्पदं स सर्वलोककार्तिकेयहरो महाहरिः ममास्तु माङ्गल्यवृद्धे हरिः द्रवन्ति दैत्याः प्रणमन्ति देवता नश्यन्ति रक्षांसि अभयान्ति सारयः यत्कीर्तनात्सो पुत्रकेसरी ममास्तु माङ्गल्यवृद्धे हरिः ऋक्पाविदं यो यजशाहि श्रीमत् सामस्त्वनि स्वस्थ समस्त स पादकं चक्रे जगद्वामनकः स सर्वदा ममास्तु माङ्गल्यवृद्धे हरिः यत्पादविन्यास पवित्रदां मही यदो वियच्च रुक्यज शामुदीरनाथ स वामनो वामशरीररूपदृक् ममास्तु माङ्गल्यवृद्धे हरिः यस्मिन् प्रयादे शूरपुपृदोद्वरात् ननामकेदात् अवनिससागरा स वामनः सर्वजगन्मयस्य सदा ममास्तु माङ्गल्यवृद्धे हरिः महाद्भुते दैत्यपदेर्महाद्वरे यस्मिन् प्रविष्टो सुभितं महासुरैः स्वामनोऽन्यस्य स्ततिदवस्तलोकदृक् ममास्तु माङ्गल्यवृद्धे हरिः सङ्ख्यैक्यसुराणां दिविभूतलसितै तदा मनुष्यैर्गगदेशसेकेसरैः स्तुतः क्रमात्यः प्रचार सर्वदा ममास्तु माङ्गल्यवृद्धे हरिः क्रान्दवा दरिद्रीं सुकनं ददादिवं मरुत्पदेर्रयः प्रददौ द्रिविष्टभं स देवेदवो भुवनेश्वरेश्वरो ममास्तु माङ्गल्यवृद्धे हरिः अनुग्रहं चापि बलोरनुत्तमं सकार यच्चत्र दोपं क्षणात् सुरास्मत्सयज्ञां च भुजस्स सर्वदा ममास्तु माङ्गल्यवृद्धे हरिः सरसातलात्येन पुरा सराश्रुताः समस्तदेवा जलसारुरूपिणा स कैडपारिर्मनुहामपुसायि ममास्तु माङ्गल्यवृद्धे हरिः निःक्षत्रियां यच्च चकार मेदिनीम् अनेकसो बाहुवनं ददाचिनत् यः कार्तवीरस्य स भार्गवोत्तमो ममास्तु माङ्गल्यवृद्धे हरिः निहत्य यो वालिन मुक्रविग्रमं निबध्य सेतुं जलदौ दशाननं जगानसान्यान् रजनीसनासौ ममास्तु माङ्गल्यवृद्धे हरिः शिशेफबालच्छगडं पपञ्चयो यमार्जनं कंसमरिं जगानस ममर्थसानूरमुखांस सर्वदा ममास्तु माङ्गल्यवृद्धे हरिः प्रातःसहस्रांसु मरीषि निर्मलं करेण प्रपद भगवान् सुदर्शनं गौमैदिकीं सापि गदामन्ददो ममास्तु माङ्गल्यवृद्धे हरिः हिमेन्दुकुन्द स्फटिकावनिर्मलं मुखानिलापूरितम् ईश्वरेश्वरः मध्याह्नकाले कपिस सङ्गमुद्वहन् ममास्तु माङ्गल्यवृद्धे हरिः ददा ब्राह्मणे प्रविकासि पङ्कजं वक्षुस्थलेन श्रियमुद्वहन् हरिः
विस्तारि पद्मायुध भद्रलोचनो ममास्तु माङ्गल्य वृद्धे हरिः सर्वेषु कालेषु समस्तदेशेषु अशेषसार्येषु ततेश्वरेश्वरः सर्वैस्वरूपैर्भगवान्नादिमान् ममास्तु माङ्गल्यवृद्धे हरिः एतत्पठन् दाल्प्य समस्तपापैः विमुच्यते विष्णुप्रभो मनुष्यः सिद्ध्यन्ति कार्याणि तथास्य सर्वान् अर्थान् वा नोति यदेक्षते तान् दुःस्वप्नः प्रसमम् उपैति पठ्यमादे स्तोत्रेऽस्मिन् श्रवणविधौ स्तोत्यस्य प्रारम्भो द्रुतम् उपयाति सिद्धिमी सह पापानि क्षभयति सास्य देवदेवः माङ्गल्यं परमपदं सदार्थसिद्धिं निर्विघ्ननाम दिगबलां श्रियं तगादि किं लोके ददिह भरत्र सापि पुंसां यद विष्णुप्रणवदियां न दाल्प्यसात्यां देवन्द्रस्त्रिभुवनमर्तलमेकबिङ्गः संसिद्धं त्रिभुवनमां स कार्तवीर्य वैदेह परमपदं प्रसाद्य विष्णुं सम्प्राप्त सकलबलप्रदो हि विष्णुः सर्वारम्भेषु दाल्प्यैकत् दुःस्वप्नशेषस पण्डितः जपते गमानिश विष्णु ददा माङ्गल्य दर्शने समं प्रत्यान्ति दुष्टानि ग्रहपीडा साधुर्णाः कर्मारम्भाश्च सिद्ध्यन्ति पुण्यमाप्नोति सोत्ततं हरेर्ददाति पत्राणि माङ्गल्यस्थितं स्तुत क्रोध्य किल कृपैस्तु रक्षां शक्तिप्रोत् देवान् नृतत्ति दृक्षया पशुपतेः अभ्यागतान् कामिनः चक्रादीन् स्वयमुत्तरुतं निजपतं वामेदरं दर्शयन् तत्त्वा ददत्तपीष्टवर्गमनिशं स्वर्गादिलोकान् विपुः नित्ये यः शिवगामिनादनयः कुर्यादिशिवं वोष्णवहम् अस्माकं बुरदच्चकास्तु भगवान् श्रीकल्पकाक् योस्करणी गोविन्दादिसुराजितो स्मृतरस राप्तै गजेन्द्रराननः वासं यच्छुद निच्चलां श्रियमभि स्वात्मावबोधं परं धारान् पुत्रवरां च सर्वविभवं कात्यायनि ईशात्मजः वन्दे कल्पगकुञ्जरेन्द्रवदनं वेदोक्तिभिः दिल्वभूः देवैः पूजितपादपद्मयुगलं पासच्चितं प्रणनिनां तन्दादीनभि षट्भुजेषु तदतं वाञ्छा प्रपतत्वाप्तये स्वापर्णामिश्रये कामधेनु मनिशं श्रीमुख्य सर्वार्थम् औमात्यम् इमं स्तवं प्रतिदिनं प्रातर्निशं यः पठेत् श्रीमत्कल्पगकुञ्जरागणन कृपा पाङ्गावलोकान्नरः यं यं कामयते स तमखिलं प्राप्नोति निर्विघ्नन्दः कैवल्यं स तदान्तिमे वयसि तत् सर्वार्थसिद्धिप्रदम् त्वमेव मम चरणं त्वां विना अन्यं न जाने त्वमेव मम चरणं त्वां विना अन्यं न जाने नान्यं स्मरामि न साश्रयामि न चिन्तयामि न भजामि नान्यं स्मरामि न चाश्रयामि न चिन्तयामि न भजामि न हि मे पुण्यं न हि नैपुण्यं न हि कारुण्यं न हि दाक्षिण्यं न हि मे सत्यं न हि साहित्यं न हि कृतकृत्यं न हि तव दौत्यं न हि मे ज्ञानं न हि ते ध्यानं न स सुविधानं न हि मौनं दानीधर माधव सुरनन्दना कान्तक्रीश्वर दासशरण्या।